स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवर्धर्थं सकल कार्य अनुकूल सिद्धर्थं श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्य मुखेन अद्य करिष्ये। गोविंद लक्ष्मी रमण गोविंद।
मानसवर्जिनः पवित्रेण विदर्शनिः यः पोदासपुनादुमान् पुनन्दुमादेवजनाः पुनन्दुमनबोधिया पुनन्दविश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमान् शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनेमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनेमहे वैश्वदेवे पुनते देव्यागात् यस्यै बह्वे स्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु अयज्ञस्यामपतयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भूः द्यावा पृथिवे पयसा पयोभिः ऋतावरे यज्ञये मापुनेताम् बृहद्भिः सवेदास्त्रभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनेमहे यः पावमानेरध्येते ऋषिभिः सम्भृतगम् रसम् सर्वगम् सपूतमश्नाते स्वदितम् मातरेश्वरा पावमानेर्यो अध्येते ऋषिभिः सम्भृतगम् रसम् तस्मै सरस्वते दुहे क्षेमगम् षट्पर्मदोदकम् पावमाने स्वस्तयनेः सुदुघाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्धयन्तु नः देवैर्देवे समाभृताः पावमाने स्वस्तयनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगुम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनान्तु माम् राजापत्यम् पवित्रम् शतोऽद्यामगुम् हिरण्मयम् तेन ब्रह्मविदो भयम् पूतम् ब्रह्म पुनेमहे इन्द्रसुनेते सहमा पुनातो सोमस्वस्यावरुणः समेज्या यमो राजा प्रभृणाभिः पुनातु माम् जातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जगातु भेषजम् शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः यक्षदक्षिणोच्छागस्य वपाया मेधसो युषेदाग्हविर्होदर्यज होदायक्षत्सरस्वते मेषस्य वपाया मेधसो युषदाग्हविर्होदर्यज होदायक्षदिन्द्रमृषभस्य वपाया मेधसो जुषदाग्हविर्होदर्यज होदाः यक्षदश्विनौ सरस्वतेमिन्द्रज्ञ सुत्रमाणमिमे सोमाः सुरामाणश्चागैर्नमेषैर्षभे सुताः
सष्पैर्नदोक्मभर्लाजैर्महस्वन्तो मदा मासरणपरिष्कृताः शुक्राः पयस्वन्तोऽमृताः प्रस्थितावो मधुश्चुतस्तानश्विना सरस्वतेन्द्रसूत्रामावृत्रः जुषन्दाग् सौम्यं मधु पिबन्दमदन्दव्यन्दो दर्यजा होता यक्षदश्विनोच्छागस्य हविष आत्ता मध्यमध्यतो वेद उद्भृतं पुराद्वेषोऽभ्यः पुरा पौरोषेयागृभः घस्तान्नोणङ्घासे अज्राणाङ्क्यवस प्रथमानाग् सुमत्क्षरोणाग् शतरुद्रियोः नामग्निष्वात्तानां पीवोपवसनानां पार्श्वतश्रोः नितश्चेदमत उत्सादतोऽङ्गादङ्गादवत्ताना करद एवाश्विना जुषेदाग्हविर्होदर्यजा होता यक्षत्सरस्वते मेषस्य हविष आवयदद्यमध्यतो मेदोद्भृतं पुराद्वेषोऽभ्यः पुरा पौरोषेयागृभः घसन्नोणङ्घस अज्राणायवस प्रथमानाग् सोमत्क्षराणाग् शतरुद्रियो नामग्नेष्वात्तानां पिवोपवसनानां पार्श्वतश्रोणितस्येतमत उत्सादतोऽङ्गादङ्गादवत्तानां करदेवग् सरस्वती जुषताग् हविर्होदर्यजा होता यक्षदिन्द्रमृषभस्य हविष आवयदद्यमध्यतो मेद उद्भृतं पुराद्वेषोऽभ्यः पुरा पौरोषेयागृभः घसन्नोणङ्घासे अज्राणायवस प्रथमानाग् सुमत्क्षराणाग् शतरुद्रियोः नामग्निष्वात्तानां पीवोपवसनानां पार्श्वतश्रोणितश्चेदमत उत्सादतो गादङ्गादवत्तानां करदेवमिन्द्रो जुषताग् हविर्होदर्यजा होता यक्षत्वनस्पतिमभिः पिष्टतमयारभिष्ठया प्रशनया धृता यत्राश्विनोच्छागस्य हविषः प्रियधामानि यत्र सरस्वत्यामेषस्य हविषः प्रियधामानि यत्रेन्द्रस्य ऋषभस्य हविषः प्रियधामानि यत्राग्नेः प्रियधामानि यत्र सोमस्य प्रियधामानि यत्रेन्द्रस्य सूत्राम्नः प्रियधामानि यत्र सवितुः प्रियधामानि यत्र वरुणस्य प्रियधामानि यत्र वनस्पतेः प्रियावाथाग्से यत्र देवानामाज्यपानां प्रियधामानि यत्र ज्ञेर्होतः प्रियधामानि तत्रैतान् प्रस्तुत्येवोपस्तुत्येवोपावस्रक्षद्रभीयसैव कृत्वी करदेवं देवो वनस्पतिर्जुषताग् हविर्होदर्यजा होता यक्षदग्निस्वेष्टकृतमयो लग्निरश्विनो छागस्य हविषः प्रियधामान्यया सरस्वत्यामेषस्य हविषः प्रियधामान्यया लेन्द्रस्य ऋषभस्य हविषः प्रियधामाने अयालग्नः प्रियधामान्ययात् सोमस्य प्रियधामान्ययालिन्द्रस्य सूत्राम्नः प्रियधामाने अयात् सवितुः प्रियधामान्ययात् वरुणस्य प्रियधामान्ययात् वनस्पतेः प्रियपाथाग्नसि अयात्
देवानामाद्यपानां प्रियधमाने यक्षादग्नेर्होतः प्रियधमाने यक्षस्वं माहिमानमाय जतामेज्य ऋषक्रणोतु स अध्वरा जातवेत्ता जुषता अग्निहविर्होदर्यजो देवं बर्हिः सरस्वती स्वदेवमिन्द्रे अश्विना तेजो न चक्षो रक्षोर्बर्हिषाद्धुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवेर्द्वारो अश्विना भिषजेन्द्र सरस्वती प्राणन्न वीर्यन्न सिद्वारो दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवे उषासा अश्विना सूत्रामेन्द्रे सरस्वते बलं न वाचास्य उषाभ्यां दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवे ज्योष्ठे सरस्वत्यश्विनेन्द्रमवर्धयन् श्रोत्रर्णकर्णयोर्यशो ज्योष्ठेभ्यः दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवी ऊर्जाहोते दुघे सुदुघेन्द्रे सरस्वत्यश्विना भिषजावतः शुक्रन्न ज्योतिस्तनयोराहुते धत्त इन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवानां भिषजाहोतार इन्द्रमश्विना वषट्कारे सरस्वते त्विषिन्न हृदय मतिं होत्रभ्यां दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवीस्तिस्रस्तिस्रो देवीरश्विनेला सरस्वती शोषन्न मध्येनाभ्यामिन्द्राय दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देव इन्द्रो नरोषग्शस्त्रिवरोधः सरस्वत्या श्वेभ्यामीयते रथाः रेतो नरोपममृतं जनेत्रमिन्द्राय त्वष्टा दधदिन्द्रियाणि वसुवने वसुधेयस्य व्यन्दयजा देवो देवैर्वनस्पतिर्हिरण्यपर्णो अश्वेभ्यः स्वपिप्पल इन्द्राय पच्यते मधु ओजो न ज्योतिर्षभो न भामं वनस्पतिर्नो दधदिन्द्रियाणि वसुवने वसुधेयस्य व्यन्दयजा देवं बर्हिर्वारे तेनामध्वरेस्तेर्नमश्वेभ्यः मूर्णं मृदा सरस्वत्या स्योणमिन्द्रते सदाः ईशाये मन्यज्ञराजानं बर्हिषा दधुरिन्द्रियं वसुवने वसुधेयस्य व्यन्दयजा देवो अग्निस्वेष्टकृद्देवान्यक्षत्यथा यथज्ञ होतारा इन्द्रमश्विना वाचा वाचज्ञ सरस्वती मग्ञ सोमज्ञ स्वेष्टकृत स्वेष्ट इन्द्रसूत्रामा सविता वरुणो भिषगिष्टो देवो वनस्पति स्वेष्टा देवा अज्यपाः स्वेष्टो अग्निरग्निना होताहोत्रे स्वेष्टकृद्यशो न दधदिन्द्रियमोर्जमपचितिज्ञ स्वधां वसुवने वसुधेयस्य व्यन्दयजा अग्निमद्याहोतारमवृणेत यं यजमानः पचन् भक्तेः
पचन् पुरोडाशान् बध्रन्नश्वेभ्याञ्चागग्र सरस्वत्यै मेषमिन्द्राय ऋषभम् सुन्वन्नश्वेभ्याज्ञ सरस्वत्या इन्द्राय सुत्राम्ने सुरासोमान् सोपस्था अद्य देवो वनस्पतिरभवदश्वेभ्यः छागेन सरस्वत्यै मेषेणेन्द्राय ऋषभेण अक्षगस्तान्मेदस्तः प्रदेपचता गृभे शतावे वर्धन्त पुरोडाशैरपोरश्विना सरस्वतेन्द्रसूत्रामा पुरासोमान् त्वामद्यर्ष आर्षयर्षेणान्नपादवर्णेतायै यजमानो बहुभ्यः असङ्गतेभ्यः एष मे देवेषु वसुवार्यायक्षत इति ताया देवादेवदानां यदुस्तस्मा यस्मा आजशाश्वाच गुरस्वेषितश्च होतरसे भद्रवाच्याय प्रेषितो मानुषसूक्तवाकाय सूक्ता ब्रूहि तेजोषि शुक्रममृतमायुष्प आयुर्मे पाहि देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां वोष्णो हस्ताभ्यामाददे इमामगृभ्रं वशनामृतस्य पूर्व आयुषे निदथेषु कव्या सा नोः अस्मिन् श्रुत आबभूवरतस्य सामन् सरमारपन्ते अभिधासे भुवनमसे यन्तासे धर्ता सत्त्वमग्निं वैश्वानरज्ञ सप्रथसङ्गच्छ स्वाहा कृतस्वगात्वा देवेभ्यः
गिरीणां परस्तात् वित्तं वेद्यम् असुराणां बिभर्ति तं जहि यदि दुर्ग इति दुहुगे हन्ता असि इति सः दर्भपुञ्जीलमिति दर्भपुञ्जीलम् उद्वृह्येत्युत्वृह्य सप्तगिरीन् पीत्वा तम् अहन् सः अब्रवीत् दुर्गादिति दुहुगात् वै आहर्तेत्याहर्ता अवोचथाः एतम् एति हर इति तम् एभ्यः यज्ञः एव यज्ञम् एति अहरत् यत् तत् वित्तं वेद्यम् असुराणाम् अविन्दन्त तत् एकं वेद्यै वेदित्वमिति वेदित्वम् असुराणाम् सा वै इयं सर्वा एव वेदिः इयति शक्ष्यामि इति तु वै अवमायेत्यवमाय यजन्ते त्रिगुंशत् पदानि पश्चात् तिरश्चि भवति षट्त्रिगुंशदिति षट् त्रिगुंशत् प्राची चतुर्विंशतिरिति चतुः विंशतिः पुरस्तात् तिरश्चि दश दशेति दश दशासमिति पद्यन्ते दश अक्षरेति दश अक्षर विराडिति विराट् अन्नं विराडिति विराट् विराजेति विराजा एव अन्नाद्यमित्यन्न अद्यम् अवेति रुन्धे उदिति हन्ति यत् एव अस्याः अमेध्यम् तत् अपेति हन्ति उदिति हन्ति तस्मात् ओषधयः परेति भवन्ति बर्हिः स्तृणाति तस्मात् ओषधयः पुनः एति भवन्ति उत्तरमित्युत्तरं बर्हिषः उत्तरबर्हिरित्युत्तरबर्हिः स्तृणाति प्रजा इति प्राजाः वै बर्हिः यजमानः उत्तरबर्हिरित्युत्तरबर्हिः यजमानम् एव अयजमानात् उत्तरमित्युत्तरं करोति तस्मात् यजमानः अयजमानात् उत्तर इत्युत्तरः यत् वै अनीशानः भारम् आदत्त इत्यादत्ते वीति वै सः लिशते यत् द्वादश साह्नस्येति सा अह्नस्य उपसद इत्युपासदः स्युः तिस्रः अहीनस्य यज्ञस्य विलोमेति विलोम क्रियेत तिस्रः एव साह्नस्येति सा अह्नस्य उपसद इत्युपासदः द्वादश अहीनस्य यज्ञस्य सवीर्यत्वायेति सवीर्यत्वाय अथो इति सलोमेति सा लोम क्रियते वत्सस्य एकः स्तनः भागी हि सः अथ एकं स्तनं व्रतम् उपेति एति अथ द्वौ अथ त्रीन् अथ चतुरः एतत् वै क्षुरपवीति क्षुरपवी नाम व्रतं येन प्रेति जातान् भ्रातृयान् नुदते प्रतीति जनिष्यमानान् अथो इति कनीयसा एव भूयः उपेति एति चतुरः अग्रे स्तनान् व्रतम् उपेति एति अथ द्वौ अथ त्रीन् अथ एकम् एतत् वै सुजघनमिति सुजघनं नाम व्रतं तपस्यं सुवर्ग्यमिति सुवहाग्यम् अथो इति प्रेति एव जायते प्रजयेति प्राजया पशुभिरिति पशुभिः यवागूः राजन्यस्य व्रतं क्रूरा इव वै यवागूः क्रूरः इव राजन्यः वज्रस्य रूपं समृद्ध्य इति समृद्ध्यै आमिक्षा वैश्यस्य पाकयज्ञस्येति पाकयज्ञस्य रूपं पुष्ट्यै पयः ब्राह्मणस्य व्रतम् पयः ब्राह्मणस्य तेजः वै ब्राह्मणः तेजः पयः तेजसा एव तेजः पयः आत्मन् धत्ते अथो इति पयसा वै गर्भाः वर्धन्ते गर्भः इव खलु वै एषः यत्
दीक्षितः यत् अस्य पयः व्रतं भवति आत्मानम् एव तत् वर्धयति त्रिव्रत इति त्रिव्रतः वै मनुः आसीत् द्विव्रत इति द्विव्रताः असुराः एकव्रत इत्येकव्रताः देवाः प्रातः मध्यन्दिने सायं तत् मनोः व्रतम् आसीत् पाकयज्ञस्येति पाकयज्ञस्य रूपं पुष्ट्यै प्रातः च सायं च असुराणां निर्मध्यमिति निमध्यं क्षुधः रूपं ततः ते परेति अभवन् मध्यन्दिने मध्यरात्र इति मध्यरात्रे देवानां ततः ते अभवन् सुवर्गमिति सुवहागं लोकम् आयन् यत् अस्य मध्यन्दिने मध्यरात्र इति मध्यरात्रे व्रतं भवति मध्यतः वै अन्नेन भुञ्जते मध्यतः एव तत् ऊर्जं धत्ते भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना परेति अस्य भ्रातृव्यः भवति गर्भः वै एषः यत् दीक्षितः योनिः दीक्षितविमितमिति दीक्षितविमितं यत् दीक्षितः दीक्षितविमितादिति दीक्षितविमितात् प्रवसेदिति प्रवसेत् यथा योनेः गर्भः स्कन्दति तादृक् एव तत् न प्रवस्तव्यमिति प्रवस्तव्यम् आत्मनः गोपीठाय एषः वै व्याघ्रः कुलगोप इति कुलगोपः यत् अग्निः तस्मात् यत् दीक्षितः प्रवसेदिति प्रवसेत् सः एनम् ईश्वरः अनुत्थायेत्यनु उत्थाय हन्तोः न प्रवस्तव्यमिति प्रवस्तव्यम् आत्मनः गुप्त्यै दक्षिणतः शये एतत् वै यजमानस्य आयतनमित्या आयतनं स्वे एव आयतन इत्या आयतने शये अग्निम् अभ्यावृत्येत्यभि आवृत्या शये देवता आह एव यज्ञम् अभ्यावृत्येत्यभि आवृत्या शये पुरोहविषीति पुरः हविषि देवयजन इति देवायजने याजयेत् यं कामयेत उपेति एनम् उत्तर इत्युत्तरः यज्ञः नमेत् अभीति सुवर्गमिति सुवहागं लोकं जयेत् इति एतत् ह वै पुरोहविरिति पुरः हविः देवयजनमिति देवायजनम् यस्या होता प्रातरनुवाकमिति प्रातः अनुवाकम् अनुब्रुवन्नित्यनुब्रुवन् अग्निम् अपः आदित्यम् अभीति विपश्यतीति विपश्यति उपेति एनम् उत्तर इत्युत्तरः यज्ञः नमति अभीति सुवर्गमिति सुवहागम् लोकं जयति आप्ते देवयजन इति देवायजने याजयेत् भ्रातृव्यवन्तमिति भ्रातृव्यवन्तं पन्था वा अधिस्पर्शयेदित्यधिस्पर्शयेत् कर्तं वा यावत् न अनसे यात वै नारथाय एतत् वै आप्तं देवयजनमिति देवायजनम् आप्नोति एव भ्रातृव्यं न एनं भ्रातृव्यः आप्नोति एको उन्नत इत्येक उन्नते देवयजन इति देवायजने याजयेत् पशुकाममिति पशुकामम् एको उन्नतादित्येक उन्नतात् वै देवयजनादिति देवायजनात् अंगिरसः पशून् असृजन्त अन्तरा सदोहविर्धाने इति सदः हविर्धाने उन्नतमित्युत नतं स्यात् एतत् वै
एको उन्नतमित्येक उन्नतं देवयजनमिति देवायजनं पशुमानिति पशुमान् एव भवति त्र्युन्नत इति त्रि उन्नते देवयजन इति देवायजने याजयेत् सुवर्गकाममिति सुवर्गकामं त्र्युन्नतादिति त्रि उन्नतात् वै देवयजनादिति देवायजनात् अङ्गिरसः सुवर्गमिति सुवहागं लोकम् आयन् अन्तरा आहवनीयमित्या आहवनीयं च हविर्धानमिति हविः धानं च उन्नतमित्युत नतं स्यात् अन्तरा हविर्धानमिति हविः धानं च सदः च अन्तरा सदः च गार्हपत्यमिति गार्हपत्यं च एतत् वै त्र्युन्नतमिति त्रि उन्नतं देवयजनमिति देवायजनं सुवर्गमिति सुवहागम् एव लोकम् एति प्रतिष्ठित इति प्रतिष्ठिते देवयजन इति देवायजने याजयेत् प्रतिष्ठाकाममिति प्रतिष्ठाकामम् एतत् वै प्रतिष्ठितमिति प्रतिष्ठितं देवयजनमिति देवायजनं यत् सर्वतः समं प्रतीति एव तिष्ठति यत्र अन्या अन्या इत्यन्याः अन्याः ओषधयः व्यतिशक्ता इति वि अतिशक्ताः स्युः तत् याजयेत् पशुकाममिति पशुकामम् एतत् वै पशूनां रूपं रूपेण एव अस्मै पशून् अवेति रुन्धे पशुमानिति पशुमान् एव भवति निरृति गृहीत इति निरृति गृहीते देवयजन इति देवायजने याजयेत् यं कामयेत निरृत्येति निरृत्या अस्य यज्ञं ग्राहयेयम् इति एतत् वै निरृति गृहीतमिति निरृति गृहीतम् देवयजनमिति देवायजनं यत् सदृश्यै सत्या आह ऋक्षम् निरृत्येति निरृत्या एव अस्य यज्ञं ग्राहयति व्यावृत्त इति वि आवृत्ते देवयजन इति देवायजने याजयेत् व्यावृत्काममिति व्यावृत् कामं यं पात्रे एव तल्पे एव मीमागुंसेरन् प्राचीनम् आहवनीयादित्या आहवनीयात् प्रवणमिति प्रावणं स्यात् प्रतीचीनं गार्हपत्यादिति गार्हपत्यात् एतत् वै व्यावृत्तमिति वि आवृत्तं देवयजनमिति देवायजनं पीति पाप्मना भ्रातृव्येन एति वर्तते न एनं पात्रे न तल्पे मीमागुंसन्ते कार्ये देवयजन इति देवायजने याजयेत् भूतिकाममिति भूतिकामं कार्यः वै पुरुषः भवति एव तेभ्यः उत्तरवेदिरित्युत्तरवेदिः सिगंहीः रूपं कृत्वा उभयान् अन्तरान् अपक्रम्येत्यपक्रम्य अतिष्ठत् ते देवाः अमन्यन्त यतरान् वै इयम् उपावर्त्स्यतीत्युपा आवर्त्स्यति ते इदं भविष्यन्ति इति ताम् उपेति अमन्त्रयन्त सा अब्रवीत् परं वृणै सर्वान् मया कामान् वीति अश्न्यवथ ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे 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 सरसिजमुखी सारस नयने हरिवक्षस्थल स्थिर निवासिनी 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 सुरुचिर मंगल सुख स्वरूपिणी हरिवक्षस्थल स्थिर निवासिनी सुरुचिर मंगल सुख स्वरूपिणी सरसिजमुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिजमुखी सारस नयने भवभय भञ्जनी भक्तजनावनी भवभय भञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भवभय भञ्जनी भक्तजनावनी भावित निजगुण भव्यप्रदायिनी भुवि परदेवते भुवि परदेवते सुविमल चरिते भुवि परदेवते सुविमल
सर्वान् मया कामान् वीति अश्न्यवथ पूर्वां तु मा अग्नेः आहुतिरित्याहुतिः अश्न्यवतै इति तस्मात् उत्तरवेदिमित्युत्तरवेदिं पूर्वम् अग्नेः व्याघारयन्तीति वि आघारयन्ति वारे वृतमिति वारे वृतं हि अस्यै शम्यया परीति मिमीते मात्र एव अस्यै ईसा अथो इति युक्तेन एव युक्तम् अवेति रुन्धे वित्तायनीति वित्त अयनी मे असि इति आह वित्ता हि एनान् आवत् तिक्तायनीति तिक्ता अयनी मे असि इति आह तिक्तान् हि एनान् आवत् अवतात् मा नाथितम् इति आह नाथितान् हि एनान् आवत् अवतात् मा व्यथितम् इति आह व्यथितान् हि एनान् आवत् विदेः अग्निः नभः नाम अग्ने अंगिरः इति त्रिः हरति ये एव एषु लोकेषु अग्नयः तान् एव अवेति रुन्धे तूष्णीं चतुर्थं हरि अनिरुक्तमित्यनिः उक्तम् एव अवेति रुन्धे सिगंहीः असि महिषीः असि इति आह सिगंहीः हि एषा रूपं कृत्वा उभयान् अन्तरा अपक्रम्येत्यपक्रम्य अतिष्ठत् उरु प्रथस्व उरुते यज्ञपतिरिति यज्ञपतिः प्रथताम् इति आह यजमानम् एव प्रजयेति प्राजया पशुभिरिति पशुभिः प्रथयति ध्रुवान् असि इति समिति हन्ति धृत्यै देवेभ्यः शुम्भस्व देवेभ्यः शुम्भस्व इति अवेति च उक्षति प्रेति च किरति शुद्ध्यै इन्द्रघोष इति इन्द्रघोषः त्वा वसुभिरिति वसुभिः पुरस्तात् पातु इति आह दिग्भ्य इति दिग्भ्यः एव एनां प्रेति उक्षति देवान् च इत उत्तरवेदिरित्युत्तरवेदिः उपाववर्तीत्युप आववर्ति इह एव वीति जयामहै इति असुराः वज्रम् उद्यत्येत्युतयत्य देवान् अभीति आयन्तातान् इन्द्रघोष इति इन्द्रघोषः वसुभिरिति वसुभिः पुरस्तात् अपेति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा Sari